सर्वेभ्यो संस्कृतप्रेमिभ्यो अत्र सम्भाषणप्रेमिभ्यो अपि अहं अस्माकं वेदसंस्कृतिसमितिपक्षतया नमस्कारम् एवम् आह्वानमपि व्याहरामि। आगच्छन्तु, अस्माकं प्रवचनसत्रस्य आरम्भं कुर्मः। प्रप्रथमं यथा वयं कुर्मः भारतमाता प्रार्थना, तदनन्तरम् अस्माकं सनातन धर्माणाम् अनुसृत्य प्रार्थनामपि कुर्मः। अस्तु, प्रप्रथमं वन्दे मातरं गायामि, तदनन्तरं शुक्लाम्बरधरं गणानां त्वा इत्यादि श्लोकान् गायामि। अस्तु। वन्दे मातरम्, वन्दे मातरम्, सुजला सुफला मलयज शीतला सस्यश्यामला मातरम्, वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनी पुल्लकुसुमित द्रुमदलशोभिनी सुहासिनी सुमधुरभाषिणी सुखदां वरदां मातरम्, वन्दे मातरम्, वन्दे मातरम्। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन् नूतिभिः सीदसादनम्। ॐ श्रीमहागणाधिपतये नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु। ॐ श्रीमहा सरस्वत्यै नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ शान्ति शान्ति शान्तिः। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। ॐ
सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 अस्तु धन्यवादः सर्वेभ्यो पुनरेकवारम् आह्वानं व्याहरामि अस्माकं गुरुवर्यः प्रवेशं कृतवान् वा नमस्कारः भवतः आरोग्यं कथमस्ति महोदय भवतः आरोग्यं कथमस्ति हरि सम्यक् अस्ति अद्य कक्षा अस्ति खलु आरम्भं कृतवन्तः चलति अस्तु धन्यवादः नमस्कारः गुरुजी आगच्छन्ति आं महोदय अस्तु 2 निमिषानन्तरम् अस्तु इदानीं तु तत्पर्यन्तं भवान् सम्भाषणं करोतु आं किञ्चित् संस्कृतभारत्याः विषये संस्कृतस्य विषये अपि किञ्चित् वदामि प्रप्रथमं तु अहं चिन्तयामि सर्वे संस्कृतभारत्याः विषये जानन्ति इति किन्तु ये जनाः न जानन्ति तेषां प्रति संस्कृतभारत्याः परिचयं करिष्यामि संस्कृतभारती संस्था NGO अस्ति नॉन गवर्नमेंट ऑर्गनाइजेशन अस्ति संस्कृतभारत्याः प्रति प्रभुत्वपक्षतः किमपि धनं न मिलति डोनेशन्स रूपेण एव भारती निधि इति रूपेण एव संस्कृतभारती संस्कृतप्रचारं संस्कृतपुस्तकमुद्रणम् एवं परीक्षान् संस्कृतपरीक्षान् अपि आयोजयति अतः संस्कृतभारती.in इति अन्तर्जालस्थानकम् अस्ति इंटरनेट वेबसाइट अस्ति तत्र कृपया गत्वा ये शक्यन्ते ते कृपया तत्र गत्वा डोनेशन ददातु इति प्रप्रथमम् अहं निवेदयामि प्रार्थयामि सर्वेषां प्रति द्वितीयमस्ति संस्कृतभारत्याः लक्ष्यमस्ति सम्भाषणतः शास्त्रपठनपर्यन्तम् इति संस्कृतभारत्याः मतिः अस्ति प्रप्रथमं सर्वे भारतीयजनाः संस्कृतभाषायां सम्भाषणं कुर्युः इति प्रप्रथमलक्ष्यम् इदानीं पर्यन्तं संस्कृतभारती कोट्यधिक जनानां प्रति 10 दिन संभाषणा शिबिरं चालितवती संस्कृतभारत्याः कार्यकर्तारः अहमस्मि अस्माकं प्रभाकर राव गुरुवर्यः अपि तत्र अस्ति सर्वे मिलित्वा कोट्यधिक जनानां प्रति संभाषणा शिबिराणि चालितानि कोट्यधिक जनाः भारतदेशे संस्कृतमाध्यमेन संभाषणं कर्तुं शक्नुवन्ति कुर्वन्ति च अस्तु तदनन्तरं प्रप्रथमं यथा अहम् उक्तवान् प्रप्रथमलक्ष्यमस्ति सम्भाषणम् इति सम्भाषणार्थं 10 दिन सम्भाषणा शिबिरम् इति संस्कृतभारती कार्यकर्तारः चालयन्ति तदनन्तरं बालानां प्रति अत्र LKG UKG तः आरभ्य 5th स्टैंडर्ड पर्यन्तमपि तदनन्तरं 5th स्टैंडर्ड तः नवमकक्षा पर्यन्तमपि तदनन्तरं 10ම कक्षातः अग्रे वयोधिक जनानां पर्यन्तमपि परीक्षा चक्रत्रयम् अस्ति अत्र चक्रत्रयम् इत्युक्ते LKG जनानां प्रति परीक्षा चतुष्टयम् अस्ति तदनन्तरं सरला सुगमा सुखदा इत्यादि परीक्षात्रयम् अस्ति
चतुष्टयमस्ति। तदनन्तरं प्रवेश परिचय इत्यादि 25 वयः तदुपरि जनानां प्रति परीक्षा चतुष्टयमस्ति। तत्तु अत्र अस्माकं भाग्यनगरे एवं तेलङ्गाणाप्रान्ते अपि परीक्षाकेन्द्राणि भविष्यन्ति। यदा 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 वयं परीक्षाः आयोजनं कुर्मः तस्मिन् समये निश्चयं भवति। ततः अत्र प्रप्रथमं सम्भाषणशिबिरे प्रवेशं करोतु। तदनन्तरं परीक्षां लिखन्तु। तत्र व्याकरणमपि किञ्चित् किञ्चित् व्याकरणमपि प्रहेलिकाः, सूक्तिः, श्लोकान् सर्वाणां प्रशिक्षणं भवति। अस्तु। अन्यत् विषयमस्ति, संस्कृतभारत्याः कार्यालयाः आभारतं सन्ति। अत्र काश्मीर देशे अपि सन्ति, अत्र केरला देशे अपि सन्ति, गुर्जर नगरे अपि प्रान्ते अपि सन्ति, अस्सां प्रान्ते अपि सन्ति। सर्वान् अस्माकं भारतदेशस्य सर्वेषु प्रान्तेषु संस्कृतभारत्याः कार्यालयानि सन्ति। तदनन्तरं विदेशे अपि इंग्लैंड मध्ये अस्ति, यूके, USA, ऑस्ट्रेलिया, कैनडा सर्वेषु देशेषु अपि संस्कृतभारत्याः कार्यालयाः सन्ति। अमेरिका देशे तु आहत्य 36 out of 50 states 36 states are having Sanskrit Bharati office. अस्तु। एवंविधरूपेण गत्वा गत्वा संस्कृत भारती तस्य कार्यक्रमानि अग्रे अग्रे। नमस्ते अंडी। आं महोदय। अस्तु, धन्यवादः। अस्माकं गुरुवर्यः आगतवान्। अस्तु, एतदेव किञ्चित् कृपया संस्कृतभारत्याः विषये जानन्तु। शक्यते चेत् किञ्चित् सहायं कुर्वन्तु। ज्ञान धन समयरूपेण सहायं कुर्वन्तु। अत्र ज्ञानम् इति संस्कृत पठनं करोतु, तदनन्तरं पाठनमपि करोतु इति ज्ञानदानमस्ति। तदनन्तरं धनदानं, तदनन्तरं समयदानमपि भवन्तः सर्वे कर्तुं शक्नुवन्ति इति प्रार्थयामि। अस्माकं गुरुवर्यः ब्रह्मश्री नरेन्द्र काप्रे वर्यः प्रवेशं कृतवन्तः। महोदय आगच्छन्तु, कृपया अस्माकं प्रवचनम् आरम्भं कुर्वन्तु इति प्रार्थयामि। प्रणमामि महोदय। धन्यवादाः आनन्दवर्ये। धर्मदृढस्तब्धमूलः वेदस्कन्धः पुराणशाखाढ्यः क्रतुकुसुमः मोक्षफलः मधुसूदनपादपो जयति। नमस्सर्वेभ्यः। वेद संस्कृति समिति द्वारा समायोजिते अस्मिन् सदाचार स्वरूपम् इति नाम्ना सुदीर्घ चिंतन प्रसंगे अद्य वयम् अग्रे चिंतनं कुर्मः। पंचदश निमेषात्मको विलम्बः अभवत् मम अनवधान कारणेन, तदर्थं क्षमा प्रार्थी अस्मि। संस्कृतस्य प्रसाराय एवं यः उपक्रमः वेद संस्कृति समितिः आयोजितवती, तत्र समितेः अध्यक्षः श्रीमान् अकेळ प्रभाकर वर्यः, तेन सह अन्ये सर्वे समितेः सदस्याः अत्यन्तम् अभिनन्दनस्य अनुकरणस्य च
पात्रभूताः समाजस्य उत्थानाय संस्कृतस्य पुनः स्थापनाय संस्कृतस्य अभ्यासाय एते प्रयत्नाः लाभकराः भवन्तु इति अस्माकं सर्वेषाम् आशयः। अस्तु, सदाचाराङ्गत्वेन भोजनं यत् अनिवार्यतया प्रत्येकं शरीरी प्रतिनित्यं करोति तद् भोजनं कथं सदाचारः भवति, तस्य स्वरूपं किं, तत्र विशेषाः के, नियमाः के, तत्र वर्ज्यं त्याज्यं निषिद्धं किं, ग्राह्यं विहितं सेवनीयं किं, तत्र देशस्य कालस्य पात्रस्य विचारः कीदृशः, एवं अनेके अंशाः अस्य अन्तर्भूताः भवन्ति। सिद्धान्तः अस्माकं भारतस्य वैदिकसाहित्यस्य उपनिषदां च उपदेशः एवमस्ति। अभक्ष्यस्य निवृत्तौ तु विशुद्धं हृदयं भवेत्, आहारशुद्धौ चित्तस्य विशुद्धिर्भवति स्वतः। अत्र महर्षेः व्यासस्य इदं वचनम्। अत्र महर्षिः व्यासः कथम् अस्मान् बोधयति वयं पश्यामः। अभक्ष्यात् निवृत्तिः भवेत्। अभक्ष्याः के इति विज्ञाय ततः अस्माकं मनः निवृत्तं भवेत्। यदा अभक्ष्य भक्षणात् मनः निवर्तते तदा तस्य परिणामः भवति विशुद्धं हृदयं भवेत्। यः अभक्ष्यं त्यजति इत्यस्य अर्थः एव यद् भक्ष्यं तदेव स्वीकरोति, तर्हि तेन तस्य हृदयं शुद्धं भवति, विशुद्धं भवति इति वदति। नाम विशेषतया शुद्धं भवति। यतो हि यस्य आहारः शुद्धः भवति तस्य चित्तं विशुद्धं भवति। अत्र अंशद्वयम् अथवा अंशचतुष्टयम् इति वयं चिन्तयामः। अभक्ष्यनिवृत्तिः हृदयस्य विशुद्धता,
शुद्ध आहारस्य सेवनं तेन चित्तस्य विशुद्धता। आहारः अनिवार्यः, शुद्धः आहारः, अशुद्धः आहारः। अशुद्धः एव अभक्ष्य रूपेण वदन्ति। तर्हि अशुद्ध आहारात् निवृत्त्या हृदयं शुद्धं भवति। शुद्ध आहारस्य सेवनेन चित्तं विशुद्धं भवति। अत्र हृदयस्य शुद्धिः अन्या, चित्तस्य शुद्धिः अन्या एवं चिन्तनीय। हृदयस्य शुद्धिः इत्यनेन शरीरस्य आरोग्यं, चित्तस्य विशुद्धिः इत्यनेन मनसः निर्मलत्वं, स्थिरत्वं, एवं चिन्तनीयम्। अंतःकरणम् इति यद् वदामः तत् अंतःकरणं यद्यपि एकः एव पदार्थः तथापि कार्यभेदेन, अवस्थाभेदेन तस्यैव चत्वारि नामानि भवन्ति। यदा तदन्तःकरणं ज्ञानेन्द्रियैः सह संगत्य बहिर्गत्वा विषयान् ध्यायति, ध्यातानां दृष्टानां विषयाणाम् अन्तः पुनरागत्य ज्ञानं जनयति, ततश्च तत्र संशयं विकल्पं जनयति। एतत् सर्वं कार्यं मनसः, अंतःकरणस्य प्रथमस्वरूपं, प्रथमं कार्यं। द्वितीयस्वरूपं, द्वितीयं कार्यं नाम बुद्धिः। मनसः नियन्त्रणं, मनसः पृष्ठे स्थित्वा मनसः उत्तमानि कार्याणि सम्पादनीयानि इति सा बुद्धिः। अस्य सर्वस्यापि आधारभूतः यः चित् अंतःकरणस्य भावः, येन सर्वं प्रकाशमयं ज्ञानमयं भवति, यत्र च परमात्मनः प्रतिबिंबं दृश्यते तन्नाम चित्तम्। अंतःकरणस्यैव स्वरूपं कार्यम्। चित्तस्य शुद्धता मनुष्य जीवनस्य अत्यन्तं महत्वपूर्णं लक्ष्यम् इति शास्त्रकाराः वदन्ति। कर्मभिः चित्तस्य शुद्धिः सम्पादनीया, शुद्धेन चित्तेन आत्मदर्शनं, ब्रह्म जिज्ञासा कर्तव्या। अंततः परमात्मनः अनुग्रहेण अपरोक्ष साक्षात्कारः, जीवन मुक्तिः,
मोक्षः अत्यंत दुःख निवृत्तिः एतत् सर्वं साधितं भवति। अस्तु, तर्हि तस्य अन्तिमस्य लक्ष्यस्य साधनाय आदौ इदं प्रधानं साधनं यत् स्वप्रयत्नेन अस्माभिः सम्पादनीयं तन्नाम चित्तस्य विशुद्धिः। व्यासः तदेव अग्रे वदति, अभक्ष्य भक्षणात् चित्तम् अशुद्धं भवति स्वतः। अभक्ष्य भक्षणेन स्वयमेव चित्तम् अशुद्धं भवति। अशुद्धे चित्ते विज्ञानं भ्रान्तं भवति। विज्ञानमिति भाति किंच तत् विज्ञानं न भवति, अपितु भ्रान्तिः भवति। सा भ्रान्तिरपि दृढा भवति। अतः प्रयत्नपूर्वकम् अभक्ष्यात् निवृत्तिः साधनीया। तत्र अभक्ष्य विषये विवरणं कुर्वन्ति, तत् षड्विधं भवति। अभक्ष्यं षड्विधं, जातिदुष्टं, क्रियादुष्टं, कालाश्रय विदूषितं, संसर्गाश्रय दुष्टं च सहृल्लेखं स्वभावतः। एवं षड्विधाः दोषाः उक्ताः। एतैः षड्विधैः दोषैः रहितः, षड्विध दोष निर्मुक्तः यः आहारः, सः आहारः चित्तस्य शुद्धये उपकरोति। एतेषां स्वरूपम् अग्रे वदन्ति। आदौ जातिदुष्टम्। जातिदुष्टम् इत्यस्य विवरणं कुर्वन्ति। नाम स्वभावतः ये पदार्थाः दुष्टाः भवन्ति तन्नाम जातिदुष्टम्। तस्य उदाहरणम् एकं वदन्ति। लशुनं गृञ्जनं चैव पलाण्डुं कवकानि च वृन्ताकं नालिकालाभु उपेयात् जातिदूषितम्। एवं केचन पदार्थाः स्वभावतः एव जातिदुष्टता इत्यस्य अर्थः जन्मतः, तत्र कोऽपि संसर्गः वा कापि क्रिया वा कारणं न भवति, अपितु स्वभावतः एव दोषाः, तन्नाम जातिदुष्टम्। अनन्तरं क्रियादुष्टम्, द्वितीयं क्रियादुष्टम्। न भक्षयेत् क्रियादुष्टं यदृष्टं पतितैः पृथक्। एवं क्रियादुष्टस्य विषये वदन्ति। नाम भोजन पदार्थ संपादन समये यायाः क्रियाः नाम कर्माणि कुर्वन्ति, तानि कर्माणि यत्र दुष्टानि भवन्ति ततः उत्पन्नः आहारः क्रियादुष्ट आहारः इति।
अनन्तरं तृतीयः दोषः कालदुष्टम्। कालदुष्टम् इत्यस्य उदाहरणं वदन्ति अश्रितं चिरसंस्थितं दधिभक्ष्यविकारांश्च मधुवर्जं तदिष्यते। यः आहारः सम्यक्तया पक्वः न भवति, अपक्वाः एव पदार्थाः चिरकालं स्थापिताः भवन्ति, यथा पयसः विकारः दधि भवति, एवं भक्ष्यपदार्थानां विकाराः भवन्ति। भक्ष्यं सम्पाद्य तत्र यदि कालः गच्छति तर्हि तत्र विकाराः जायन्ते, स्वयमेव सः पदार्थः दूषितो भवति। तत्र केवलं मधु इति यः पदार्थः पुष्पेभ्यः चित्वा चित्वा मक्षिकाः सङ्गृह्णन्ति तन्मधु, तस्य कालदुष्टत्वं न भवति। मधु पुराणं मधु अधिकं सगुणम् इति वदन्ति। तथैव संसर्गदोषः इति चतुर्थः दोषः। सुरालशुन संसृष्टं पीयूषादि समन्वितम्। उत्तमं पयः अस्ति, उत्तमं पायसमस्ति, उत्तमं मोदकादि पदार्थाः सन्ति, किञ्च तत्र सुरायाः अथवा लशुनस्य यदि संसर्गः भवति तर्हि ते पायसादि पदार्थाः मोदकादि पदार्थाः अपि दुष्टाः भवन्ति। एवं प्रकारेण संसर्गदुष्टता उक्तवन्तः। ईदृशस्य आहारस्य त्यागः कर्तव्यः। अनन्तरं विचिकित्सितम् इति कथितम्। विचिकित्सितस्य आहारस्यापि त्यागः कर्तव्यः। सहृल्लेखम् इति तत्र कथितम्। नाम यस्य अन्नस्य सेवनेन परिणामः कीदृशः भवेत् इति विषये यत्र सन्देहः भवति, अस्माकं ज्ञानेन दर्शनेन तत्र दोषाः न दृश्यन्ते। जातिदोषः वा क्रियादोषः वा संसर्गदोषः वा साक्षात् न दृश्यते, किञ्च मनसि सन्देहः जायते। एषः पदार्थः मम आरोग्यं जनयेद्वा अनारोग्यं जनयेद्वा, मम हितकरो भवेद्वा अहितकरो भवेद्वा, एवं यस्य पदार्थस्य विषये मनसि सन्देहः भवति सः आहारः सहृल्लेखः इति कथयन्ति। तादृशस्य आहारस्यापि त्यागः एव कर्तव्यः। पीयूषः इति साधारणतया वयं पीयूषं नाम अमृतम् इति अमृतस्य विषये पीयूषपदस्य प्रयोगं कुर्मः।
तद्भवतु। किञ्च लोके पीयूषपदेन अन्यः कश्चन आहारः तत्र वदन्ति पीयूषः अभिनवं पयः। वर्षाकाले आरम्भदिवसेषु यदा महती वृष्टिः भवति तेन नदी कूपतडागादिषु नूत्नं मृत्तिका मलमिश्रितं जलं प्रवहति आगच्छति। तत् नूतनं जलं पीयूषपदेन कथितमस्ति इति अमरकोशे अस्य विवरणं कृतम्। पीयूषोऽभिनवं पयः इति अमरसंहेन अभिधानात्। अभिनवं पयः इत्यस्य अन्यः कश्चन अर्थः वदन्ति प्रसवानन्तरं 10 दिवसपर्यन्तं यत् पयः तन्नाम अभिनवं पयः। अस्माकं गृहे गौः वा महिषी वा अजा वा प्रसूते प्रसवानन्तरं प्रसवदिनमारभ्य 10 दिनपर्यन्तं यत् पयः भवति तत्पयः अभिनवम् इति कथितम्। तस्य अभिनवपयस्य अभिनवं यत् पयः तस्यापि त्यागः कर्तव्यः। तत्पयः न सेवनीयम्। तत् पीयूषपदवाच्यं भवति। रसदुष्टं विकाराद्धि रसस्य इति शास्त्रेषु निरूपितमस्ति। रसस्य विकारेण अथवा विकारैः रसः दुष्टः भवति। एवं सामान्यतया उक्त्वा अग्रे जातिदुष्टपदार्थानां धर्मशास्त्रानुरोधेन आयुष्शास्त्रानुरोधेन विवरणं कृतमस्ति। सर्वेपि जातिदुष्टपदार्थाः एकत्र लभन्ते इति न। केचन जातिदुष्टपदार्थाः नदी प्रान्तेषु, केचन जातिदुष्टपदार्थाः पर्वतप्रान्तेषु, केचन जातिदुष्टपदार्थाः अरण्यप्रान्तेषु, एवमेव केचन जातिदुष्टपदार्थाः ऋतुभेदेन, यथा वर्षासु केचन जातिदुष्टाः भवन्ति, केचन शरदि हेमन्ते जातिदुष्टाः भवन्ति, केचन वसन्ते जातिदुष्टाः भवन्ति। एतत् सर्वं तत्तद्देशे ये धर्मज्ञाः शिष्टाः तथा च आयुर्वेदज्ञाः वैद्याः लोकोपकाराय जीवन्ति तेषाम् अनुसरणेन ज्ञातव्यं भवति। अत्र जातिदुष्टः पदार्थः कः, यतः तस्य सेवनं मया न कर्तव्यम्। अस्तु, तद्विषये अत्र
अधिकं ये ज्ञातुमिच्छन्ति ते ग्रन्थस्य अभ्यासेन ज्ञातुं शक्नुवन्ति। तथैव क्रियादुष्टानां विषये अपि अस्माभिः अत्यन्तं जागरूकैः भाव्यं। नाम भोजन सम्पादनावसरे, भोजन निर्माणावसरे याः याः क्रियाः अस्माभिः क्रियन्ते, यानि यानि कर्माणि तत्र भवन्ति, तानि सर्वाणि कर्माणि अत्यन्तं विवेकेन श्रद्धया कर्तव्यानि भवन्ति, येन तत्र क्रियादोषः अन्ने न भवेत्। अन्नं यदि क्रियादोषदुष्टं भवति तर्हि तादृशस्य अन्नस्य सेवनेन हृदयस्य विशुद्धता न भवति। तत्कारणेन चित्तस्य शुद्धिः बहु दूरे एव तिष्ठति। अतः क्रियाशुद्धता विषये अत्यन्तं जागरूकता आवश्यकी भवति। तथैव कालदुष्टता, एवं अनेके विषयाः अत्र प्रतिपादिताः सन्ति। कालानुरोधेन कदा किं न भक्षणीयम् इति विषये अनेके नियमाः शास्त्रेषु प्रसिद्धाः सन्ति। कश्चन पदार्थः भानुवासरे निषिद्धः भवति, कश्चन पदार्थः सोमवासरे निषिद्धः भवति। एवं वारानुरोधेन, तिथ्यनुरोधेन, मास पक्ष ऋत्वनुरोधेन अपि पदार्थानां दुष्टता प्रतिपादिता। तत्सर्वमपि विज्ञाय मनुष्यस्य आहारग्रहणम् आवश्यकम्। अत्र भोजने रसार्थं लवणं स्वीक्रियते। तस्य लवणस्य स्वरूपं किं, किं लवणं शुद्धं भवति, किं लवणं त्याज्यं भवति, तदपि अत्र प्रतिपादितम्। सैन्धवं लवणं चैव यच्च मानससंभवं पवित्रे परमे येते प्रत्यक्षे अपि नित्यशः। सिन्धोः जातं सैन्धवम्, एवं प्रकारेण सैन्धवस्य अत्यन्तं पवित्रता प्रतिपादिता। यत् मानसे उत्पद्यते, नाम पर्वतेषु यद् उत्पद्यते, तस्यापि पवित्रता नाम आहारयोग्यता वदन्ति। केचन रक्तपदार्थाः, तेषां विषये अपि पुराणवचनैः संगृह्य केचन विशेषाः अत्र प्रतिपादिताः। अग्रे तिथिविशेषेण केचन पदार्थाः प्रतिपाद्यन्ते। तत्र कूष्माण्डं बृहतीं चैव तरुणीं मूलकं तथा श्रीफलं च कलिङ्गं च धात्रीं प्रतिपदादिषु इति क्रमशः एते पदार्थाः त्याज्याः इति।
यथा प्रतिपद्यां कूष्माण्डस्य सेवनं न कर्तव्यम्, द्वितीयायां बृहति इति प्रसिद्धस्य शाकस्य सेवनं न कर्तव्यम्, तृतीयायां मूलकस्य सेवनं न कर्तव्यम्, चतुर्थ्यां श्रीफलस्य नाम बिल्वफलस्य सेवनं न कर्तव्यम्, पंचम्यां कलिंगफलस्य सेवनं न कर्तव्यम्, एवं आमलकस्य सेवनं एकस्यां तिथौ निषिद्धमस्ति, एकस्यां तिथौ नारिकेलस्यापि निषेधः अस्ति, एकस्यां तिथौ कपालस्यापि निषेधः अस्ति। कूष्माण्डः अन्यः, कपालः अन्यः। कूष्माण्डे एव प्रायः लोके वयं त्रयः भेदाः पश्यामः, तत्र एषः एकः। नाम यः रक्तवर्णः भवति सः कपालः, यः श्वेतवर्णः भवति सः कूष्माण्डः। अस्तु। पटोलम् इति काचन शाखा भवति, तस्य अपि एकस्यां तिथौ निषेधः। मसूरिका इति तस्याः अपि एकस्मिन् दिवसे निषेधः। उदुम्बरस्यापि एकस्मिन् दिवसे निषेधः। तिलानामपि एकस्मिन् दिवसे निषेधः। एवं एतानि 15 शाकानि प्रतिपदादितिथिषु क्रमेण वर्जयेत्। एवं एते पदार्थाः सर्वथा निषिद्धाः इति न, किञ्च पक्षे एकस्मिन् दिने एतेषां निषेधः भवति। एवं धात्रीफलस्य भानुवासरे निषेधः, शुक्रवासरे श्रीफलस्य निषेधः, मंदवासरे शमीफलस्य निषेधः, एवमपि वारानुरोधेन निषेधाः सन्ति। पुनः पयसः विषये केचन विशेषाः वदन्ति। सन्धिने अनिर्दशा वत्सगोपयः परिवर्जयेत्, औष्ट्रम् एकशफं स्त्रैणम् आरण्यकम् अथाविकम्। या संधिनी भवति, गौः वा महिषी वा अजा वा, तस्याः पयः न सेवनीयं तावत् कालपर्यन्तं। यावत् कालपर्यन्तं सा संधिनी भवति तावत् कालपर्यन्तं तस्याः पयः त्याज्यं भवति। संधिनी इत्यस्य अर्थद्वयं वदन्ति। तत्र एकः अर्थः, या सामान्यतः दोहकालः प्रातः सायम् इति द्विवारं भवति, किञ्च या द्विवारं पयः न प्रयच्छति अपि तु केवलम् एकवारम् एव दुग्धं यच्छति, सा अपि संधिनी। या च एकां वेलाम् अतिक्रम्य दुह्यते सा संधिनी, तथा च या च वत्सान्तरेण संधीयते सा संधिनी। नाम यस्याः वत्सः समीपे नास्ति अथवा मृतः, तदानीं तस्याः दोहनार्थं वत्सः कल्पनीयः इति कृत्वा अन्यस्याः वत्सम् आनीय तेन अस्याः पयः दुह्यते, सा अपि संधिनी। तादृशस्याः गावः दुग्धं न सेवनीयम्। अनन्तरम् अनिर्दशा,
तस्याः पयः अपि न सेवनीयः। अनिर्दशा नाम प्रसवानन्तरम् अनिष्क्रान्तदशाः अनिर्दशा। प्रसवानन्तरं 10 दिनपर्यन्तं सा निर्दशा इति कथ्यते। तर्हि अनिर्दशा तावत्पर्यन्तं तस्याः पयः न स्वीकर्तव्यं। पूर्वम् अभिनवं पयः इति अंशे अपि एषः विषयः आगतः। अनन्तरं या मृतवत्सा अथवा अवत्सा एतासां पयः परिवर्जयेत्। पुनः श्रवत्पयस्तनी यस्याः स्तनेभ्यः स्वयमेव पयः स्रवते सा स्यन्दिनी, तस्याः पयः न स्वीकर्तव्यम्। तथैव यमसूः तस्याः पयः अपि न स्वीकर्तव्यम्। यमसूः इत्यस्य अर्थः या यमलं जनयति। एवं अजामहेश्योः अनिर्दशयोः पयः वर्जयेत्। गो महिषि अजानाम् अनिर्दशानां पयः न पेयम् इति वसिष्ठस्मरणात्। अत्र पयः न सेवनीयम्। अस्तु वयं पयः न स्वीकुर्मः न पिबामः, किञ्च तेन पयसा दधि निर्माय स्वीकुर्मः तर्हि तदर्थं वदन्ति पयोग्रहणात् तद्विकाराणामपि निषेधः। पयसः निषेधः इत्यस्य तात्पर्यं पयसः ये ये पदार्थाः उत्पन्नाः भवन्ति तेषां सर्वेषामपि निषेधः। क्षीराणि यानि अभक्ष्याणि तद्विकाराशने बुधः सप्तरात्रं व्रतं कुर्यात् प्रयत्नेन समाहितः। एवं यदि कश्चन अभक्ष्य क्षीरं स्वीकरोति तेन उत्पन्नानां पदार्थानां सेवनं करोति तर्हि तद्दोषपरिहारार्थं सप्तरात्रव्रताचरणं कर्तव्यं, येन तस्य शुद्धता भवति। पुनः अग्रे वदन्ति यस्याः पयः न स्वीकर्तव्यं तस्याः शकृन्मूत्रादीनाम् अपि निषेधः। अस्माकं पञ्चगव्यादिपदार्थेषु तथा च भूमिलेपनादिषु गोमयम् आवश्यकं भवति। औषधरूपेण आहाररूपेण च गोमूत्रमपि आवश्यकं भवति। तर्हि गोमूत्रं गोमयं कस्याः स्वीकर्तव्यं तर्हि तत्रापि एषः एव विषयः। यस्याः पयः निषिद्धं तस्याः गोमूत्रमपि निषिद्धं। तर्हि एतत् कालदुष्टतारूपेण नाम तावत्कालपर्यन्तं निषिद्धं। यावत्पर्यन्तं सा स्यन्दिनी भवति, यावत्पर्यन्तं सा अवत्सा भवति, यावत्कालपर्यन्तं सा अनिर्दशा भवति, तावत्पर्यन्तं निषेधः। तदनन्तरं स्वीकर्तुं शक्यते। एवमेव यासां स्तनद्वयं भवति तासाम् अपि पयः निषिद्धम्। तत्र अपवादः अजा।
अजा द्विस्तनी किंच अजायाः पयः निषिद्धं नास्ति किंच अजा भिन्नाः याः द्विस्तन्यः तासां पयः निषिद्धमेव। तथैव याः अरण्ये भवन्ति तासामपि निषिद्धम्। तत्र केचन विशेषाः कथिताः सन्ति। अग्रे पुनः वदन्ति न्यूनाधिकस्तनीया तु या चान्या भक्ष्यहारिणि तयोर्दुग्धं न पातव्यं न होतव्यं कदाचित्। यस्याः स्तनाः न्यूनाः अथवा अधिकाः या च अन्येषाम् आहारं स्वीकरोति तयोः अपि दुग्धं न स्वीकर्तव्यं, होमार्थमपि न उपयोक्तव्यम्। अस्मिन् विषये अनेके विशेषाः सन्ति। पराशरः वदति दुर्बला व्याधिसंयुक्ता पुष्पिता या द्विवत्ससूः सा साधुभिर्न दोग्धव्या वणिक्भिः सुखमीप्सुभिः। या गौः दुर्बला अस्ति, या गौः व्याधिग्रस्ता अस्ति, या च पुष्पिता अस्ति, या च वत्सद्वयं जनितवती, तादृशीनां गवां पयः न स्वीकर्तव्यम्, दोहनमेव न कर्तव्यम्। साधवः अपि दोहनं न कुर्युः। ये गोपालाः ते अपि दोहनं न कुर्युः। अपि तु केवलं वत्सः एव दुग्धं पिबेत् अथवा तस्याः आरोग्यप्राप्तये तां विसृजेत्। एवं नन्दीपुराणे एकं वचनं कपिला यस्य गौश्च स्यात् अनग्नेर्ब्राह्मणस्य तु सयाति नरकं घोरं दुस्तरं तु तमोमयम्। यस्य गृहे अग्निहोत्रं न भवति, नित्यं अग्निसेवनं यस्य गृहे न भवति तस्य गृहे कपिला गौः न भवेत्। अनग्निकः यदि कपिला गौः पालयति, तस्याः क्षीरं स्वीकरोति, तर्हि सः तमोमयं दुस्तरं नरकं याति गच्छति इति नन्दीपुराणे अस्ति। एवम् आपस्तम्भस्य वचनं कश्चन क्षत्रियः वा वैश्यः वा शूद्रः वा स्वस्वधर्मे निरताः सन्ति, किंच यदि सः कपिलायाः दुग्धं पिबति तर्हि सः पुण्यरहितः भवति, तस्य पुण्यं न भवति, नान्योऽस्ति अपुण्यकृत्, सः अपुण्यकारकः भवति। एवं भविष्यपुराणे वचनं घृतञ्च कापिलं क्षीरं नवनीतं तथा दधि उपजीवन्ति ये शूद्राः ते यान्ति नरके अशुचौ। कापिलं घृतं कापिलं क्षीरं कापिलं नवनीतं कापिलं दधि नाम कपिलायाः दुग्धं दधि नवनीतं घृतम् एतेन ये जीवन्ति ते नरके पतन्ति।
तेन कापिलं पयः केवलं होमार्थं तदनन्तरं होमशेषस्य प्रसादरूपेण स्वीकारः तदर्थमेव प्रयोक्तव्यम् अन्यथा तत्सर्वं वत्साय एव। कपिलालक्षणम् अन्यत्र वदन्ति व्यवहारे अपि प्रसिद्धमस्ति। एवं जातिदुष्टपदार्थानां निरूपणं कृत्वा इदानीं क्रियादुष्टः आहारः कः तद्विषये वदन्ति। ओदनं तु पुनः पक्वं नारिकेलरसं तथा पक्वं तोयम् अभूयिष्ठम् ब्राह्मणो नैव भक्षयेत्। ओदनं नाम दक्षिणदेशे अन्नम् इति प्रसिद्धम्। भक्तं नाम पक्वतण्डुलाः ओदनमिति। ओदनं नाम पक्वतण्डुलाः। तस्य एकवारमेव पाचनं भवेत्। द्विवारं पक्तं चेत् सः ओदनः क्रियादुष्टो भवति। नारिकेलरसः अपि तथैव, नाम नारिकेलजलम्। नारिकेलजलं द्विवारं यदि पुनः पक्वं भवति तर्हि तत् दुष्टं भवति। तत्सर्वं त्याज्यम्। घृतात् फेनं घृतान् मण्डं पीयूषं दधि च आर्द्रगोः समुद्रम् अरिचाक्तन्तु तथा पर्युषितं दधि। एवं याज्ञवल्क्यस्य वचनं। घृतात् उद्धृतं फेनमात्रं मण्डमात्रं वा तदपि न भक्ष्यम्। आर्द्रगोः नाम प्रसवानन्तरं 10 दिनपर्यन्तं यत् पूर्वम् उक्तं तदपि न स्वीकर्तव्यमिति याज्ञवल्क्यस्य वचनं। दीर्णतक्रम् अपेयञ्च नष्टस्वादु च फेनवत् वृथा कृसरसंयाव पायसापूप शष्कुलीः। दीर्णं तक्रम् अपेयं भवति। दीर्णं नाम स्फुटितम्। तदर्थम् इदानीं वयं किं वदामः, अत्र उत्तरभारते अत्यन्तं प्रसिद्धं भवति किं वदन्ति, पनीर् पनीर् इति। दीर्णं तत् शुद्ध आहारः इति न, तद् अपेयं भवति। नष्टस्वादु च फेनवत् तदपि त्याज्यं भवति। निमित्तं विना यदि कृसरस्य संयावस्य पायसस्य अपूपस्य शष्कुलीनां च निर्माणं यदि क्रियते तत्सर्वमपि दुष्टं भवति। नाम केनचन निमित्तेन एव एतेषां पाकः भवेत्। तत्र भगवते देवतायै निवेद्य प्रसादरूपेण अनन्तरं सर्वैः सह स्वीकर्तव्यम् इत्यत्र तस्य तात्पर्यम्। यतोहि न पचेत् अन्नमात्मनः। स्वस्य आहारार्थम् अन्नसेवनं न कर्तव्यम्, अपि तु देवतानां कृते अतिथीनां कृते वृद्धबालानां कृते पाकः कर्तव्यः। तेषां सर्वेषां भोजनानन्तरं यत् अवशिष्टं भवति तस्यैव सेवनं गृहस्थः कुर्यात्।
यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनम् इति गीतायां तस्य तात्पर्यं तत्। एवं क्रियादुष्टविषये विचारमुक्त्वा कालदुष्टविषये अपि अधिकमत्र चिन्तयन्ति। अत्यम्लं शुक्तम् आख्यातं निन्दितं ब्रह्मवादिभिः अनम्लं ईषदम्लं वा यद्वस्तु तत्कालान्तरेण द्रव्यान्तरसंसर्गेण वा अत्यम्लं भवति तच्छुक्तम्। यद् अत्यम्लम् अस्ति अत्यम्लम् अति अम्लं तस्य त्यागः कर्तव्यः। नाम यथा दधि यदा नूतनं भवति तदा तु तत्र आम्लः रसः अस्ति, किंच ईषदाम्लं भवति। तत्र यदि अधिकः कालः गच्छति तर्हि तस्य आम्लता वर्धते। केचन अधिकम् आम्लं भवेत् इति कारणेन स्थापयन्ति। अधिकम् आम्लं कृत्वा अनन्तरम् एव आहाररूपेण स्वीकुर्वन्ति। न केवलं दधि विषये अपि तु इड्ली दोसा इत्यादीनां निर्माणसमये ढोकला इत्यादि पदार्थानां निर्माणविषये एते विकाराः भवन्ति। तदर्थमेव एते उत्तमाहाररूपेण ज्येष्ठाः वैद्याः न अंगीकुर्वन्ति। यतो हि तत्र कालदोषः भवति, शुक्तरूपः कश्चन दोषः तत्र आगच्छति। स्वभावतः यत् अत्यम्लं भवति तत्र तु दोषः नास्ति। यथा तिन्तिणी स्वभावतः एव तत्र अत्यन्तम् आम्लदोषः भवति, अथवा आमलकः तत्र आम्लरसः भवत्येव, तेषां तु दोषः नास्ति। एवं प्रकारेण कालदुष्टपदार्थानां विषये बहु अत्र चिन्तितमस्ति। अस्तु, अत्र कश्चन पृष्टवती सप्तरात्रौ व्रतं किमर्थमिति। अस्तु, दोषपरिहारार्थं व्रताचरणं प्रायश्चित्तरूपेण तादृशस्य आहारस्य सेवनेन यो दोषः जातः तेन दोषेण या चित्तस्य अशुद्धता तस्य निवारणार्थं तत्र चिन्तयन्तु। अस्माकं भारतीयसंस्कृतौ केवलं बुद्धेः याचना नास्ति, सुमतिः अपि आवश्यकी। बुद्धिः भवेत्, सा उत्तमा बुद्धिः भवेत्। तदर्थमेव मतिश्च मे सुमतिश्च मे। इदानीं विश्वे सर्वत्र केवलम् अधिका बुद्धिः भवेत् एवमेव सर्वे इच्छन्ति, प्रार्थयन्ते, किंच भारतीयाः तथा न। प्रायः सर्वे हनुमान चालीसा पठन्ति। तत्र स्मरन्तु, कुमति निवार सुमति के संगी। अस्माकं या कुमतिः अस्ति सा तां निवारय, सुमतिम् अस्मासु स्थापय, तदर्थं प्रार्थना। तर्हि अत्रापि आहारस्य शुद्धता अभक्ष्यस्य त्यागः किमर्थमित्युक्तौ सुमतिरक्षणाय, सुमतिप्राप्तये, कुमति निवारणाय। तदर्थम् एते सर्वे विशेषाः।
अहं स्वीकरोमि किं भविष्यति? सामान्यतया किमपि न भवति, किञ्च बुद्धिः दुष्टा भवति। बुद्धौ ये दोषाः, बुद्धौ या दुष्टता आगच्छति तं दोषम् इति वयम् इदानीं न मन्यामहे। किञ्च वस्तुतः तादृशं चिन्तनं भवति भारतीयानां, तदर्थमेव तद्व्रतमिति। दोषाणां निवृत्तये एवं बहुत्र यत्र यत्र वयं प्रायश्चित्तमिति वदामः, व्रतमिति वदामः, तत्र तात्पर्यम् एतावदेव यत् अस्माकं बुद्धिः अथवा बुद्धिः बहुवचनं बुद्धयः निर्दुष्टाः पुनः उत्तमाः भवेयुः। तदर्थम् आहारसेवनम्, आहारशुद्धौ सत्त्वशुद्धिः, सत्त्वशुद्धौ ध्रुवा स्मृतिः। यादृशं भक्षयेदन्नं बुद्धिर्भवति तादृशी इत्यादि वचनानां तात्पर्यम् ईदृशमेव अस्ति। एवं केचन विशेषाः अद्य अस्माभिः चिन्तिताः। अत्रैव क्रमशः कालदुष्टपदार्थाः यथा निरूपिताः, अग्रे संसर्गदुष्टपदार्थानां निरूपणमस्ति। तर्हि संसर्गदोषाः के? तेन कीदृशी हानिः, संसर्गदोषः कथं वर्जनीयः, एवं विचारः यः अग्रे अस्ति तस्य वयम् अग्रिमे भानुवासरे चिन्तनं कुर्मः। इदानीम् अद्यतन चिन्तनं समापयामि। सर्वेभ्यः धन्यवादाः, प्रणामाः। संस्कृतस्य अभ्यासः आहारशुद्धेः फलम् इत्येव वयं चिन्तयामः। यस्य आहारः शुद्धः भवति, दोषरहितः भवति, यः अभक्ष्य त्यागं करोति, तस्य यथा बुद्धिः विशुद्धा भवति, चित्तं विशुद्धं भवति, सः एव उत्तमः संस्कृतः भवति। तस्य मुखे संस्कृतं भवति। तदर्थं वेदसंस्कृतिसमितेः एते प्रयत्नाः। अतः एव लघु लघु वाक्यैः वाक्यानि अहं वदामि, शनैः शनैः वदामि। सर्वे संस्कृतं वदेयुः, सर्वेषां मुखे संस्कृतं भवेत्। केवलम् अहम् एकः एव वक्ता इति न भवेत्। अस्मिन् विषये वा, संस्कृतस्य विषये वा, अन्येषां विषये वा, किञ्च संस्कृतेन सर्वे चिन्तनं कुर्युः। तदर्थं भानुवासरस्य एषः वर्गः। अतः अहम् इदानीम् अत्र समापयामि। यथा पूर्वं कृपया सर्वेपि वाक्यद्वयं वा भवतु, वाक्यत्रयं वा भवतु, किञ्च संस्कृतेन सम्भाषणं कुर्वन्तु। तदर्थमहं सर्वान् सादरम् आह्वयामि। ओम सत्सत्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै
नारायणायेति समर्पयामि। ओम तत्सत्। पुनः प्रणमामि महोदय। नमस्कारः। अस्तु, अत्र गुरोः आज्ञानुसारं, गुरोः सूचनानुसारं कृपया संस्कृतमाध्यमे, संस्कृतभाषायाम् अत्र वक्तुं कृपया अग्रे आगच्छन्तु। प्रप्रथमं 10 निमेषपर्यन्तं संस्कृतमाध्यमे एव भाषणं प्रचलति। कृपया ये संस्कृतं किञ्चिदपि वक्तुम् इच्छन्ति ते कृपया अग्रे आगच्छन्तु। संस्कृतमाध्यमे, संस्कृतभाषायां भाषणं ददातु, वदन्तु इति प्रार्थये। काप्रे महोदय नमस्कारः। नमस्ते नमस्ते। मम एक अन्य प्रश्नः अस्ति। वदतु वदतु। पितृकार्यविषये यदि कोऽपि स्वयं कर्तुं न शक्यते, अतः किं करणीयं? शास्त्रविधि स्वल्प वदतु महोदय। अवगतम्। अवश्यं। तत्र अनेके विकल्पाः शास्त्रे प्रतिपादिताः। यदि स्वयं कर्तुं न शक्नोति तर्हि प्रथमः विकल्पः प्रतिनिधिं प्रकल्प्य करणीयम्। यजमानप्रतिनिधिरूपेण कमपि एकं बन्धुं वा ब्राह्मणं वा नियोज्य मदर्थं त्वं कुरु इति तस्मात् साधनीयम् इति एषः प्रथमः विकल्पः। तदर्थमपि अनुकूलता नास्ति। द्रव्यस्य वा मनुष्यस्य वा स्थानस्य वा अनुकूलता नास्ति। तर्हि द्वितीयः विकल्पः केवलं पूजनं कृत्वा भोजनार्थं सामग्रीदानं। भोजनार्थं तण्डुलाः, शाकाः, शाकानि, अन्ये पदार्थाः, तेषां दानम्। एषः द्वितीयः विकल्पः। तदर्थं समयः, शक्तिः, अनुकूलता नास्ति। तर्हि केवलं स्मरणं, मानसिकं पितॄणां पूजनं कृत्वा जलेन तर्पणं, तिलतर्पणं तिलतर्पणं कर्तुं शक्यते। शक्यते। एषः अपि विकल्पः। गोभ्यः ग्रासदानं पितृप्रीतये, एषः अपि विकल्पः। एतत् किमपि कर्तुं शक्तिः नास्ति तर्हि अपराह्णकाले सूर्याभिमुखं स्थित्वा सर्वेषां पितॄणाम् आवाहनं, स्मरणं, क्षमापणं कृत्वा माम् अनुगृह्णन्तु इति प्रार्थनम्। तेनापि पितरः तृप्ताः भवन्ति। अस्माभिः पितृकार्यं समापितम् अथवा आचरितम् इति भवति। एवम् अनेके विकल्पाः सन्ति। धन्यवादः महोदय, धन्यवादः, महान् धन्यवादः। अस्तु, नमो नमः। अत्र रत्नं भगिनी हस्तम् उत्थापितवती। कृपया रत्नं भगिनी वदतु। ब्रह्मश्री काप्रे महोदय नमस्कारः। संसर्ग आहारम् इत्यर्थं फंगस फार्म्ड फूड वा? महोदय पुनः वदन्तु कृपया। पुनः वदतु।
संसर्ग आहारम इति किम्? इत्यर्थं फंगस फॉर्म्ड फूड वा? तत्तु दुष्टमेव। संसर्गः नाम सान्निध्यम्, स्पर्शदोषः, मिश्रणदोषः, क्षीर संसर्गः। क्षीर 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 मिश्र आहारम next day should not be eaten. ओम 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 सत्यम सत्यम तथैव। So fungus formed is something that is spoiled. तत्तु कालदुष्टं भवति। कालदोषः अन्यः, संसर्गदोषः अन्यः। उदाहरणार्थं भवत्याः हस्ते मोदक लड्डुकः अस्ति अस्ति अकस्मात् तत्र काकः वा श्वानः वा आगत्य दशति तर्हि काकसंसर्गेण दुष्टः भवति। एवं नाम स्पर्शदोष। अशुद्धपदार्थेन सह शुद्धपदार्थस्य, अशुद्ध आहारेण सह शुद्ध आहारस्य संसर्गः नाम समीपता मेलनम्। धन्यवादः महोदय। अस्तु नमो। एकः श्लोकः वदामि महोदय। सर्वेभ्यः नमस्कारः। गायत्री महोदय वदन्तु। मम अम्बा सर्वदा वदति एतत् श्लोकम्। अन्नं ब्रह्मा रसं विष्णु भोक्ता देवो जनार्दन एवं ध्यात्वा तथा ज्ञात्वा अन्नदोषो न लिप्यते। इदानीं महोदय एतदेव उक्तवान्। सर्व समाचारं अन्नं कृते एव किं खादव्यं किमपि न खादव्यम् एतद्वत् उक्तवान् खलु। आम् सत्यम्। एतत् श्लोके एतत् श्लोकस्य अर्थः अन्नं ब्रह्म स्वरूपम्। अन्नस्य तत्त्वं विष्णुस्वरूपम्। भोक्ता भोक्ता इत्युक्ते यः खादितुम् इच्छन्ति तदन्नं सः भोक्ता। भोक्ता तु महेश्वरः इत्युक्ते। एतद् वयं प्रकल्प्य अन्नं खादव्यम्। तदा किमपि एतद् अन्ने किमपि दुर्गुणानि भवन्ति चेत् तत् सारं वयं कृते न आगच्छति। इति श्लोकस्य अर्थम्। आम् महोदय। अस्तु महोदय। अस्तु उत्तममस्ति। किमपि अत्र अन्नं दोषाः सन्ति चेत् क्षम्यताम्। चिन्ता नास्ति महोदय। अत्र अन्नम् इत्युक्ते शुद्ध अन्नम् इति, असंसर्ग अन्नम् इति, अकालदोष अन्नम् इति स्वीकर्तव्यम्। अस्तु धन्यवादः। गौतम मुखर्जी महोदय। मम प्रश्न अशुद्ध पदार्थ संस्पर्शने शुद्ध पदार्थ अपि अशुद्ध पदार्थ परिणत शुद्ध पदार्थ instead of always शुद्ध पदार्थ getting contaminated by ashuddha padartha, can the reverse happen, like ashuddha padartha gets purified because of the contact of the shuddha padartha? Like tulsi, for example, it is told that tulsi, ganga jal, when they are put on certain unclear things, they get purified. Impure things, they get purified.
Is it possible, Guruji, please? महोदय अत्र काप्रे महोदय अत्र प्रश्नः अस्ति अशुद्धवस्तुं शुद्धं कर्तुं शुद्धं शुद्धवस्तुना शुद्धं कर्तुं शक्नुमः वा? शुद्धवस्तुना वस्तूनि शुद्धं भवति वा इति प्रश्नः। अस्तु, मुखर्जी महोदय नमस्ते। नमस्ते। तत्र शुद्धिविषये केन कथं कस्य शुद्धिः तस्य निर्णयः शास्त्रवचनेनैव कर्तव्यम्। तस्मात् शास्त्रं प्रमाणन्ते। शुद्धिप्रकरणं शुद्धिकाण्डः इति शास्त्रे स्वतन्त्रः काण्डः अस्ति, स्वतन्त्रं प्रकरणम् अस्ति। कालेन अग्निना वायुना जलेन एवं शुद्धिः कल्पिता, किंच कस्य शुद्धिः कथं सम्पादनीया, तत्र विधिः कः इत्यादि सर्वं शुद्धिप्रकरणे ज्ञेयम्। सर्वस्य शुद्धिः समाना न भवति। बाह्यशरीरस्य शुद्धिः एकविधा, वस्त्राणां शुद्धेः प्रयत्नः अन्यः भवति, पात्राणां शुद्धिः अन्यथा कर्तव्या, एवं गृहस्य शुद्धिः अन्यथा भवति। एकः एव उपायः सर्वत्र न भवति। ततश्च कथम आचरणेन शुद्धिः तद्विषये अपि शास्त्रं प्रमाणं। यथा रोगनिवारणम् औषधम् इति सामान्यं, किंच कस्य रोगनिवारणाय किम् औषधं, तस्य सेवनं कथं, तस्य मात्रा का, तत्सर्वं यथा वैद्यः एव वदेत् तथा शुद्धिविषये शास्त्रमेव प्रमाणम्। यदि भवतः प्रश्नः एकस्य अंशस्य विषये अस्ति तर्हि अस्य शुद्धिः कथमिति वक्तुं शक्यते। यथा वयं पूजार्थं पुष्पाणि आनयामः, तेषां शुद्धिः प्रोक्षणेन शुद्धिः भवति। प्रोक्षणेन एवं सामान्यतया भवति। कस्य शुद्धिः इति चिन्तनीयम्। अशुद्धता कीदृशी इत्यपि चिन्तनीयम्। क्वचित् स्नानेन शुद्धिः, क्वचित् आचमनेन शुद्धिः, क्वचित् प्राणायामेन शुद्धिः, क्वचित् मौनेन शुद्धिः। एवं देशकालपात्रानुरोधेन शुद्धिः कल्पनीया भवति, न तु स्वबुद्ध्या इति तावदेव। अस्तु महोदय, धन्यवादः। धन्यवाद। अन्ये जनाः वक्तुम् इच्छन्ति? किमपि विषयं नीत्वा भाषणं कुर्वन्तु। गुरुजी, अहं प्रतिदिनं पञ्चवाक्यानि संस्कृतेन अभ्यासं अकरोमि। अस्तु, उत्तममस्ति। नमस्कारः। सम्भाषणकृते
अवश्यम् एवमेव भगिनी भवेत् शनैः शनैः अभ्यासेन उत्तमं भवति अहम् इदानीं 10-दिनशिबिरस्य किञ्चित् अभ्यासं अकरोमि कृतवती कृतवती तदन्तु किञ्चित् भाषा अभ्यासं भवति अभ्यासं भवति क्षम्यतां महोदय अस्तु उत्तममस्ति उत्तमकार्यम् उत्तमप्रयत्नमस्ति इदानीं कानिचन पदानि जानीमः वयम् अहं प्रभाकरः पठति प्रभाकर इज रीडिंग प्रभाकरः पठति इज रीडिंग he is reading सः पठति he is reading प्रभाकरः पठति अर्थात् वर्तमानकाल रीडिंग कानिचन क्रियापदानि अद्य जानीमः पठति रीडिंग नमति डूइंग नमस्कारं वदति स्पीकिंग and then pashyati seeing pruchhati asking gacchati going dhavati running asti is there tishtati staying there or standing there atati moving here and there nindati blaming hasati laughing pachati cooking kridati playing khadati eating hasati laughing gayati singing likhati writing vahati carrying pibati drinking charati grazing bhavati asti vartate all are same asti means bhavati means is there bhavati it will happen happening like that nayati अर्थात taking along not to bring taking along with going going with something ichhati ask liking vikasati is blossoming patati falling spurati is blinking yes correct blinking spurati blinking yachati giving sravati means నీళ్ళు కారుతున్నాయి కదా కారటం అంటానికి స్రవతి flowing sravati is flowing or leaking sravati is leaking actually or flowing also flowing is not sravati vahati is pravahati is flowing but sravati is leaking patati is falling so like that we have learned some again I will read patati reading namati namaskaram doing namaskaram vadati speaking pasyati drinking seeing pruchhati asking gacchati going dhavati running so how the words sentences will be there now how to make sentences with the same verbs we take a person who is doing that work and use that kriya use that verb kriya padam so karta padam kriya padam balaha patati balaha is karta patati is the kriya so balaha patati one karta one kriya who is doing that work is karta
Who is doing that kriya? Kriya padam tat karyam kah karoti sah karta. Balah patati. Balah kim karoti? Patati. Balah kim karoti? Patati. Balah patati. Sishyah namati. Agrajah क्रीडति. अग्रजः वदति. जनकः पश्यति. पितृ अर्थात बालः अर्थात बॉय. शिष्यः अर्थात शिष्य विद्यार्थी. अग्रजः अर्थात ब्रदर, एल्डर ब्रदर. जनकः अर्थात जनकः इज फादर. पितृव्यः अंकुल, फादर्स ब्रदर. पुत्रः सन. अश्वः इज हॉर्स. वृक्षः ट्री. सेवकः सर्वेंट. भिक्षुकः इज बेगर. सः निंदति. सः इज दैट पर्सन. ही. I am this person, nearby person. Amba, mother. Anuja, younger sister. Agraja, elder sister. Suta, daughter. Rama, name of the person, Rama, lady. Bala, Balika. Ganga, name of the person or Ganga river. Sita, name of the person. Aja, name of the lady, Mahila. Aja is the Meka. goat. Meka. Goat. Meka, Sheep. goat, Meka. Sanja, evening. Sa, that lady. Iyam, this lady. Pushpam, Pushpam. Phalam, Phalam. Nayanam, eye. Mitram, friend. Jalam, water. Tat, that one. So, how to make sentences for this? One karta, one kriya. That's all. Vartamana kalam. Balaha patati. Sishyah namati. Agrajah vadati. Janakah pasyati. Pitruvyaha pruchati. Putraha gacchati. Ashvaha dhavati. Vrukshah asti. Sevakah tishtati. Vikshukah atati. Saha nindati. Ayam hasati. Amba pachati. Anuja kridati. Agraja khadati. Suta hasati. Rama gayati. Bala likhati. Ganga vahati. Sita pivati. Aja charati. Sanja bhavati. Sa nayati. Iyam ichhati. Pushpam vikasati. Phalam patati. Nayanam spurati. Mitram echati. Jalam sravati. Tat patati. So, Vakya Rachana Arthat Kriya Karta. Kriya Karta Militva Vakyam Bhavati. Ite abhyasam kartum avashyakam. तथैव चिन्तित्वा तद् योजनं कृत्वा सम्भाषणम् आरम्भं कुर्वन्तु, अभ्यासं कुर्वन्तु. I am able to write sentences according to some grammar, but when it comes to spontaneous talking, I am not able to get talking. So तत्कारणा एव एतत् सम्भाषण श्रवणकार्यक्रमम् इति वेबिनार् वगैरह वयं योजयामः. I am able to write sentences. I am able to write sentences according to grammar. रत्नं महोदय, एका सूचना अस्ति. संस्कृतमाध्यमे सम्भाषणं करणीयं चेत् संस्कृतमाध्यमे एव चिन्तनमपि कुर्वन्तु. अत्र किं भवति, भवती तेलुगुमाध्यमे चिन्तनं करोति, तेलुगुमाध्यमे किं भवति, वाक्यं बृहत् भवति. अतः संस्कृतमाध्यमे वक्तव्यं चेत् किञ्चित् कष्टं भवति. अस्तु, अतः किं कर्तव्यं, संस्कृतमाध्यमे सम्भाषणं कर्तव्यं चेत् पदद्वयं वा पदत्रयं वा एव उपयोगं करोतु. प्रप्रथमनियममस्ति. सम्भाषण आरम्भसमये, अभ्यासस्य आरम्भसमये प्रप्रथमं किं कर्तव्यं, पदद्वयं वा पदत्रयं वा एव उपयोगं कृत्वा वाक्यनिर्माणं करोतु. यथा पश्यन्तु, बालकः विद्यालयतः आगच्छति, पर्याप्तम्. आगत्य
भोजनं करोति पर्याप्तम् एवं प्रप्रथमं प्रारम्भं करोतु अभ्यासं कुर्वन्तु तदनन्तरं तु सुलभरीत्या आगच्छति धन्यवादः महोदय। किं भवति अस्माकं दोषं तु एवम् अस्ति तेलुगु भाषायां चिन्तनं कृत्वा तदनन्तरं संस्कृतमाध्यमे परिवर्तनं कृत्वा वक्तुम् इच्छन्ति एतत्तु न भवति महोदय एतत्तु सम्यक् नास्ति अपि अस्तु अतः प्रप्रथमं तु लघु लघु वाक्य निर्माण प्रयत्नं कुर्वन्तु लघुवाक्यं पदद्वयं वा पदत्रयं वा एवमेव तदनन्तरं किं कर्तव्यम् अस्माकं सप्तककाराः सन्ति किं कुत्र कति कदा कुतः कथं किमर्थम् अस्तु अत्र बालकः आगच्छति प्रश्न किं कदा आगच्छति सायंकाले आगच्छति बालकः सायंकाले आगच्छति पदत्रयं वाक्यमस्ति पदत्रयस्य वाक्यमस्ति इदानीम् अस्तु किमर्थम् आगच्छति अत्र क्रीडार्थं बालकः सायंकाले क्रीडार्थम् आगच्छति पदचतुष्टयम् इदानीम् एवमेव कृत्वा अग्रे अग्रे गच्छन्ति महोदय प्रारम्भे तु दीर्घवाक्य निर्माणं तु कष्टं भवति अतः तेलुगु माध्यमे चिन्तनं त्यजतु संपूर्णरूपेण त्यजन्तु चिन्तनं तु मनसि अपि प्रातःकाले भवति उत्तिष्ठति तस्मिन् समये किं कर्तव्यम् अहं दन्तधावनं करिष्यामि अहं स्नानं करिष्यामि स्नानार्थं फेनकम् उपयोगं करिष्यामि शुद्धस्नानं करिष्यामि शिरसि स्नानं करिष्यामि इति लघु लघु वाक्यान् चिन्तयन्तु दन्तधावनं कोल्गेट् उपयोगं कृत्वा करिष्यामि लघु लघु वाक्यानि पचनं करिष्यामि अद्य अल्पाहारम् उपमा पचामि इति लघु लघु वाक्यानि प्रप्रथमं चिन्तनं कुर्वन्तु तत्र किञ्चित् किं भवति वोकाबुलरी इति वदन्ति खलु आङ्ग्लमाध्यमे वोकाबुलरी बिल्डिंग आवश्यकं प्रप्रथमं तु वोकाबुलरी बिल्डिंग कथम् आगच्छति पदकोशः कथं भवति एवमेव मनसि अभ्यासं कुर्वन्तु प्रप्रथमं द्वितीयं तु अहं वदामि तेलुगु माध्यमम् आङ्ग्ल पदानां विना वदन्तु तेलुगु माध्यमे अत्र कोऽपि मार्गं न जानन्ति रोड् इति एव किन्तु मार्गः संस्कृत माध्यमे अतः प्रप्रथमं तु लघु लघु वाक्यानि द्वितीयं तु तेलुगु माध्यमे विना आंग्ल भाषा पदानाम् उपयोगं कृत्वा वदन्तु अतः सम्यक्तया मासाभ्यन्तरे एव भवती संस्कृत माध्यमेन संभाषणं कर्तुम् अवश्यं शक्नोति धन्यवादः महोदय अस्तु प्रयत्नं कुर्वन्तु महोदय पद ज्ञान कृते संस्कृत भारतेः पुस्तकं विक्रयणं करोति संस्कृत पद चित्रकोशः सत्यम् अत्र सर्वमस्ति अत्र नाममस्ति चित्रमपि अस्ति चित्रमस्ति अत्र नामपदं वा क्रियापदं वा अपि अस्ति क्रियापदं वा अस्ति आङ्ग्लभाषायामपि अतः लिखितवन्तः आम् उत्तमपुस्तकं पुस्तकं सामान्यरूपेण कानिचन पदानि वयं वदामः तानि पदानि कृते एतत् पुस्तकम् अत्यन्तम् उत्तमम् अस्ति आम् अन्ते क्रियापदानि अभ्यास कृते अत्यन्तम् उत्तमं पुस्तकम् अस्ति एतत् पुस्तकं नीत्वा किमपि सन्देहः अस्ति पुस्तकं पश्यतु नाम किमस्ति सर्वाणि पदानि अस्ति तत्र कथं लिखितवन्तः देवालयस्य नामानि विद्यालयस्य पुस्तकस्य क्रीडा कृते कालकृते आकाशकृते जलकृते भूमिकृते वृक्षाकृते वृक्षभागाकृते विविधवर्णानि कृते
विविध पुष्पाणि कृते, विविध फलानि कृते, कृषि कृते, उद्यान परिकरणानि कृते, तथैव शाकाः कृते, अल्पाहारः भोजन कृते, तथैव वयं नित्यजीवने के पदानि वयं कानि पदानि वयं प्रयोगं कुर्मः, तानि पदानि सर्वेभ्यः तत्र प्रकृतवन्तः, चित्तवन्तः। तो तथैव पश्यन्तु, उत्तमपुस्तकमस्ति। अभ्यासकृते अस्तु, भवतु महोदय। कामाक्षी श्रीनिवासन गायत्री इति एका महिला अत्र पृष्टवती केषु दिनेषु तिथिषु कस्य भोजनस्य स्वीकरणीयम् इति किमपि सूची प्राप्तुं शक्नुमः वा इति। अवगतं महोदय? काप्रे महोदय, अहं न जानामि। काप्रे महोदय, सूची इति कस्मिन् दिने किं खादितव्यम्? न खादेयम् इति वक्तुम् आचारः, परन्तु किं खादनीयम् इति आम्, न खादितव्यम् इति एव न जानामि। आम्लः रविवासरे न खादव्यं तथैव वदन्ति खलु, सामान्यतया वयं जानीमः, तथैव वदन्ति। किन्तु तिथि अपि सा पृच्छति, तिथि प्रतिदिनं सात्विकाहारं कर्तुं शक्नुमः। किमपि कानिचन व्रतसमये, व्रतपूर्वदिने रात्रौ न खादव्यं, तथैव नियमानि सन्ति। किन्तु सा पृच्छति किमपि सूची प्राप्तुं शक्नोमि वा इति। प्रयत्नं कर्तुम् आवश्यकम्। किञ्चित् कष्टं तथैव लिखित्वा ज्ञानमपि आवश्यकं खलु। काप्रे महोदयं सम्पर्कं कृत्वा लिखितुम् आवश्यकम्। एतत्तु क्लेशः महोदय। अस्तु अस्तु महोदय, समापनं कुर्मः वा? हरि ओम् तथैव अवश्यम् अवश्यं महोदय, समापनं कुर्मः। महोदय, काप्रे महोदय, वदतु। एका महिला पृच्छति, वदतु। किं कस्मिन् दिने कस्मिन् तिथौ किं खादितव्यं किं न खादितव्यम् इति सूची प्राप्तुं शक्नोमि वा इति। अस्तु अवश्यम् अहं मम सङ्ख्यां प्रयच्छतु महोदय। सम्पर्कं करोति चेत् अहं लिखित्वा प्रेषयिष्यामि। अस्तु, अत्र लिखामि वा महोदय? लिखतु। कामाक्षी श्रीनिवासन गायत्री। आं महोदय। अवश्यम्। అందరూ ప్లీజ్ జాయిన్ అవర్ గ్రూప్ సో దట్ యూ కెన్ అందరికీ ఒకేసారి ఇన్ఫర్మేషన్ ఇస్తుంది. तथैव आगामिनि వాళ్ళు अहं सम्पाद्य प्रयच्छामि भवते, भवान् समूहे स्थापयतु। अस्तु वा महोदय? अस्तु, धन्यवादः। धन्यवादः। अस्तु, अहं विरमामि वा इदानीं? नमस्कारः, धन्यवादः। विरमामः महोदय। नमो नमः। आगामि रविवासरे भवान् भवति खलु? अवश्यम्। अस्तु, नमस्कारः। नमो नमः। अस्तु महोदय, समापनं कुर्मः वा? महोदय, कामाक्षी महोदय, अत्र अहं स्थापितवान्, ब्रह्मश्री काप्रे वर्यस्य दूरवाणीसङ्ख्याम् अत्र स्थापितवान्। कृपया एकवारं वार्तालापं कुर्वन्तु। कामाक्षी श्रीनिवासन महोदय। धन्यवादः। अस्तु महोदय, समापनं कुर्मः वा? किमपि समापनं कुर्मः।
आम् अस्तु अस्तु सर्वेभ्यो पुनः धन्यवादान् व्याहरामि। अत्र कृपया आगच्छन्तु। अन्य भवन्तः मित्रगणान् अत्र आह्वयन्तु। अत्र अत्युत्तम विषयान् श्रोतुं ज्ञातुं शक्नुवन्ति सर्वे जनाः। अस्तु धन्यवादः। आगामि भानुवासरे पुनः आगच्छन्तु अवश्यम्। आम् आगामि भानुवासरे समसमये कृपया समसमये शीघ्रमेव प्रवेशं कुर्वन्तु। अस्तु धन्यवादः। स्वस्तिवाक्यानि स्वस्तिश्लोकानि पठामि। ॐ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी। देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु पौत्रिणः। अधनाः सधनाः सन्तु जीवन्तु शरदां शतम्। सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अस्तु स्वस्ति धन्यवादः। डॉक्टर बाबू महोदयम् आह्वयामि। महोदय कृपया आगच्छन्तु। अस्तु जनगणमन गीतं कृपया अत्र गायन्तु। एक सूचना राजगोपाल महोदय दत्तवान्। महोदय मुखर्जी महोदय शृणोतु। दर्भतृणस्य स्थापन स्थानाहारादिषेधन शक्तिः भवति। सो दर्भ प्रयोगं करोति चेत् शुद्धिः भवति इति राजगोपाल महोदय लिखितवान्। आम् अस्तु बाबू महोदय जनगणमन रामः। जनगणमन अधिनायक जय हे भारत भाग्य विधाता। पंजाब सिंध गुजरात मराठा द्राविड उत्कल वंगा। विंध्य हिमाचल यमुना गंगा उच्छल जलधि तरंगा। तव शुभ नामे जागे तव शुभ आशीष मागे। गाहे तव जय सदा। जन गण मंगलदायक जय हे भारत भाग्य विधाता। जय हे जय हे जय हे जय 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 हे। जय हिंद। स्वस्ति।